सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। आशीर्वादः। रामकृष्णपरमहंसस्य पत्नी शारदादेवी सर्वजनवत्सला, अतः बहवः तां दृष्ट्वा स्वस्य कष्टं निवेद्य सान्त्वनं प्राप्य अपगतभाराः भवन्ति स्म। शारदादेवी अपि सर्वेषां कष्टकथाः आद्यन्तं श्रुत्वा यथायोग्यं सान्त्वयित्वा उपदेशवचनानि वदति स्म। अथ एकदा काचित् शारदादेवीं द्रष्टुम् आगता। सा अवदत्, मातः, मम पतिः कश्चन वैद्यः। सः वृत्तिजीवने प्रभूतं धनं सम्पादयतु इति आशीर्वादं करोतु भवती इति। क्षणं विचिन्त्य शारदादेवी अवदत्, कारणद्वयेन अहं तथा आशीर्वादं कर्तुं नार्हामि इति। किं तत् कारणद्वयम्? आश्चर्येण पृष्टवती सा महिला। तदा शारदादेवी उक्तवती, प्रथमं कारणं तु प्रभूतं धनं स्यात् चेत् जीवने सुखं प्राप्येत इति नास्ति, किन्तु लोकः तु सुखार्थं धनसम्पादनमेव इच्छति। भ्रान्तिः तथा चिन्तयताम्। धनाभावे अपि सुखिनः सन्ति असङ्ख्याः। धने सत्यपि असुखिनः अपि सन्ति अपारप्रमाणेन एव। अतः स्पष्टं यत् धनं न अवलम्बते सुखम् इति। द्वितीयं कारणं किम्? महिला अपृच्छत्। भवत्याः पत्या यदि प्रभूतं धनं प्राप्तव्यं स्यात् तर्हि रोगिणां संख्या अधिका भवेत्। अहं तु सदा प्रार्थये सर्वे सन्तु निरामयाः इति। एवं स्थिते भवत्याः पतिः प्रभूततया धनं सम्पादयतु इति आशीर्वादं कुर्वती परोक्षतया रोगिणां संख्यायां वृद्धिः भवतु इति आशयं कथम् अहं प्रकटयितुम् अर्हेयम्? अतः भवदुक्तप्रकारेण आशीर्वादं कर्तुं नार्हामि एव अहम्। तथापि सुखिनौ भवतां, निरामयौ भवतां, लोकोपकारकौ भवतां च इति आशीर्वादं तु अवश्यमेव करोमि इति। शारदादेव्याः आशीर्वादं नूतनां दृष्टिं च प्राप्य ततः निर्गतवती सा महिला।